नमस्कार आज आपण भगवद्गीतेचा चौथा अध्याय ऐकणार आहोत त्यापूर्वी माझी सगळ्यांना विनंती आहे आराध्य चॅनलला सबस्क्राईब करा व्हिडिओला लाईक करा शेअर करा आणि व्हिडिओच्या खाली हरे कृष्ण म्हणायला विसरू नका आणि या चॅनलला सगळे गीताईचे एक ते अठरा अध्याय मी लोड केलेले आहेत गीताईचे अध्याय म्हणजेच भगवद्गीतेचा मराठीतील भाषांतर आहे ओविबद्ध भाषांतर आहे तर ते भाषांतरही तुम्ही अजिबात ऐकायला विसरू नका ती भगवद्गीताच आहे फक्त मराठीतली आहे तर नक्की गीताही ऐका भगवद्गीता ऐका आणि चला आता आपण सुरुवात करूया भगवद्गीतेचा चौथा अध्याय ओम श्री परमात्मने नमहा श्रीमद्भगवद्गीता अथ चतुर्थोऽध्यायः श्रीभगवानुवाच इमौ विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत् एवं परम्परा प्राप्त इमं राजर्षयो विदुः सकालेनेह महता योगो नष्टः परंतप स ये एवायम मया तेद्य योग प्रोक्त पुरातन भक्त सिमे सखा चेती रहस्यम हे तदुत्तम अर्जुन उवाच अपरम भवतो जन्म परै जन्म विवस्वतः कथमेतद्विजानीयान् त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन सर्वाणि न त्वं परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं पवित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्मकर्म च मे दिव्य मे वै यो वैत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रितः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तौ स्थैव मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः काङ्क्षन्तः कर्मणां सिद्धि यजंत इह देवता क्षिप्रं हि मानुषे लोके सिद्धिर भवति कर्मजा चतुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारम अपि मां विद्ध कर्तारम न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मायोभिजानाति कर्मभिर्न स बध्यते एवै ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्म पूर्वै पूर्वे कृतम् किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात् वा मोक्षसे शुभात् कर्मणो ह्यपि बोद्धव्यं बोद्धव्यै च विकर्मणः अकर्मणश्च बोद्धव्यं कर्मणो गतिः कर्मण्यकर्मयः पश्येद् अकर्मणि च कर्मयः सबुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत् यस्य सर्वे समारम्भा कामसङ्कल्पवर्जितः ज्ञानाग्निदग्धकर्माणन् तमाहुः पण्डितं बुधा त्वा कर्म फल संगन नित्य तृप्तो निराश्रय कर्मण्य भी प्रवृत्तोपि नैव केंचित करोति सह निराशिर्यत चित्तात्मा त्यक्त सर्व परिग्रह शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समस्सिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना दैवमेवापरे यज्ञै योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञै यज्ञेनैवोपचुह्वति श्रोत्रादिनिन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादिन्विषयानन्य इन्द्रियाग्निषु जुहति सर्वाणिन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञा यद्न्या, योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रतः अपाने जुहति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान्प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदो यद्न्य यज्ञक्षपितकल्मषः यज्ञशिष्ठामृतभुजो यान्त्युर्ब्रह्मसनातनं नायल्लोकोऽस्ति सत्ययज्ञस्य कूतो न्यः कुरु सत्तम एवं बहुविधा वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वा नैव ज्ञात्वा विमोक्षसे श्रेयान् द्रव्यमयाद् यज्ञा ज्ञानयज्ञः परन्तप सर्व कर्म खल कर्माखिल पार्थ ज्ञाने परिसमाप्य तद्विधि प्रणिपातेन परिप्रश्न सेवया उपदेक्ष ज्ञान ज्ञानीनदर्शिन यज्ञावा न पुनर्मोहम एवं यासी पांडव ये न भूताण्य शेषेण दृक्षस्यात्मन्यतोमई अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृतमः सर्वै ज्ञानप्लवे नैव ब्रुजिनं संतरिष्यसि यथैधाउसी भस्म सात कुरु तेर्जुन ज्ञानाग्नि सर्वकर्मा भस्म सात कुरु ते तथा नहीं ज्ञान सदृश पवित्र इह विद्यते तत्स्वय योग संसिद्ध काले नात्मनि विंदती श्रद्धा वालभते तत्पर संयतेंद्रिय ज्ञानं लाशाचिग्छति श्रद्धान संशयात्मा विनश्यति नाल्लोकस्ती न परो न सुखं संशयात्मन योगस्यस्तकर्माण ज्ञान सच्छिन्न संशय आत्मवंत कर्मा निबध्नती धनंजय तस्माज्ञान सूत हृत्स ज्ञान सिनात्म चिवैन संशय योगम भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषसु ब्रह्म योगशास्त्रे श्रीकृष्ण संवाद ज्ञानक संयासे योग श्री चतुर्थ्याय श्रीकृष्णर्पणमस्तु धन्यवाद